ष्टोत्तरशतनामस्तोत्र स शङ्खचक्रं स सपीतवस्त्रं सरसिरुहेक्षणं सहारवर्षस्थल कौस्तुभश्रियं नमामि विष्णुं शिरसा चतुर्भुजम् अष्टोत्तरशतं नाम्नां विष्णोरतुलतेजसा यस्य श्रवणमात्रेण नरो नारायणो भवेत् विष्णुर्जिष्णुर्मषट्कारो देवदेवो वृशाकपि दामोदरो दीनबिन्धुरादिदेवोदिदेसुधा पुण्डरीका परानन्दा परमात्मा परात्परा परशुधारी विश्वात्मा कृष्णा कलिमलापः कौस्तुभोद्भासितोरस्को नरो नारायणो हरि हरो हरप्रिया स्वामी वैकुण्ठो मुखा ऋषिकेशो प्रमेयात्मा पराहो धरणीधरा वामनो वेदभक्ता च वासुदेवसनातना वी रामो विरामो वीरतो रावणारीरमापदी वैकुण्ठवासी वसुमान् धनदो धरणीधरा धर्मेशो धरणीनाथो ध्येयो धर्मभृदाम्बरा सहस्रशीर्षा पुरुषा सहस्राचा सहस्रपाद सर्वग सर्ववित् सर्वशरण्यसाधुवल्लभा कौसल्यानन्दना श्रीमान् दिक्षा कुलविनाशका जगत्कर्ता जगत्भर्ता जगज्जेता जानकी वल्लभो देवो जयरूपो जलेश्वरा शीराब्दिवासे शीराब्दितनया वल्लभस्तदा क्षेशस्यै पन्नगारे वाहनो बिष्टरश्रवा माधवो मधुरानाधो मोहदो मोहनाचना दैत्यारी पुण्डरीकाक्षो यच्चुदो मधुसूदना सोमसूर्यातिनयनो नृसिंहो भक्तवत्सला नित्यो निरामया शुद्धो नरदेवो जगत्प्रभु हयग्रीवो जिदरिपुरूपेन्द्रो रुक्मिणीपदी सर्वदेवमय श्रीशा सौम्य सौख्यप्रदा स्रष्टा विश्वक्सेनो जनार्दना यशोदातनयो योगी योगशास्त्रपरायणा रुद्रात्मको रुद्रमूर्ती राघवो मधुसूदना इति ते कथितं दिव्यं नाम्नामष्टोत्तरं सदम् सर्वपापहरं पुण्यं विष्णो रमिद तेजसा दुःखदारिद्र्यदौर्भाग्या नाशनं सुखवर्धनम् प्रातरुद्धाय विप्रेन्द्रा पठेदेकाग्रमानसा तस्यां नश्यन्दि विवतां राशया सिद्धिमाप्नुयात्